ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం స్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిశ్చేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. భద్రం కర్ణేభిః శృణుయామ దేవాః. భద్రం పశ్యేమాక్షభిర్యజత్రాః. స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः. స్వస్తి న పూషా విశ్వవేదాः. స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః. స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి. త్వమేవ కేవలం కర్తాసి. త్వమేవ కేవలం ధర్తాసి. త్వమేవ కేవలం హర్తాసి. త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి. త్వం సాక్షాదాత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं चिन्मयः. त्वमानन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दाद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयोऽभिज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते. सर्वं जगदिदं त्वत्तस्तिष्ठति. सर्वं जगदिदं त्वयि लयमेष्यति. सर्वं जगदिदं त्वयि प्रथ्येति. त्वं भूमिरापो नलो निलो नभः. त्वं चत्वारि वा आक्पदानि. त्वं गुणत्रयातीतः. त्वम् अवस्थात्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्तु वरोम्. गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परधरः अर्धेन्दुलसितं तारेण ऋद्धम्. एतत्तव मनुस्वरूपं. गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः. सैषा गणेशभिद्या गणकर्षिः निःसृत्गायत्री छन्दः गणपतिर्देवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदरा एकदंताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः. ओम निधनपतये नमः. निधनपदान्तिकाय नमः. ऊर्ध्वाय नमः. ऊर्ध्वलिंगाय नमः. हिरण्याय नमः. हिरण्यलिंगाय नमः. स्वर्णाय नमः. स्वर्णलिंगाय नमः. दिव्याय नमः. दिव्यलिंगाय नमः. भवाय नमः. भवलिंगाय नमः. सर्वाय नमः. सर्वलिंगाय नमः. शिवाय नमः. शिवलिंगाय नमः. जलाय नमः. जललिंगाय नमः. आत्माय नमः. आत्मलिंगाय नमः. परमाय नमः. परमलिंगाय नमः. एतत्सोमस्य सूर्यस्य सर्वलिंगत्वं स्थापयति पाणिमन्त्रं पवित्रम्
सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमानं भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलनाय नमः सर्वभूतगमनाय नमो मनोत्पलाय नमः घोरेभ्यो घोरघोरघोरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णमुखाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णविग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे राधीराय धीमहि तन्नो अग्निः प्रचोदयात् महादेवेश विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साई रामाय विद्महे आत्मारामाय धीमहि तन्नो भवा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वम् यद्भूतं यश्च भव्यम् उदाम्बरतत्त्वस्यैशानः तदन्नेनातिरोहति एतावानस्य महिमा अयोध्यायाश्च पुरुषः आदोऽस्य विश्वाभूतानि प्रभादस्यामूलं दमे प्रभातोदयेत् पुरुषः पुनः ततो विश्वं चक्रामद आशानसने हवि तस्मात् विराडजायत विराजो हतिपूरुषः प्रजातो अत्यरिष्यत पश्चाद्भूमिमनोभरः यत् पुरुषेण हविषा एव यज्ञमदन्वदः तदन्दास्यासीकाद्यम् ग्रीष्मयज्ञस्वरद्दविः तत्राशासन्वरिदयः सविदग्रवाः देवायत्यज्ञं दन्वाः अवत्नन् पुरुषं वशं तमयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयसन्ता ताध्याऋषयश्च ये तस्मादज्ञात् सर्वहृदः सम्प्रतं पशुताध्यम् अशोगश्चागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादज्ञात् सर्वहृदः वितस्सामाणि सक्षुरे हन्दागंसि सक्षुरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केशो भयादतः रामो हसक्षुरे तस्माद्घाता अजावयः यत्पुरुषं व्यततुः यदिदाव्यकल्पयन् मृतं यमस्य गौबाहो कावोरोपादाविच्छयत् ब्राह्मणो समहमासीत् बाहोराजन्यः कृतः ऊरोदतस्य गत्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमामनसो जातः दक्षो सूर्यो अजायत भारेन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम्
श्रीष्णोभ्यो समवर्तत अभ्यां भूमिस्तोत्राः तथा लोकागं मगल्वयन् वेदनाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विदित्यधीरः कामानि कृत्वा विमधनीयदास्ते तावरस्ताद्यमुदाजहार अग्रप्रविद्वान् मणिधरसहस्रतः एवं विद्वान् अमृतः भवति अन्यपन्थायनाय विद्यते यज्ञेन यज्ञमयसन्तदेवाः धर्माणि प्रथमाध्यासन् देहागं महिमानस्य सन्ते यत्र पूर्वे साध्यासन्ति देवाः ॐ नमो नारायणाय ॐ पृथिवीरथाक्ष विश्वकर्मणः समवर्ततादि तस्य द्वष्टा विदधद्रूपमेधे तत्पुरुषस्य विश्ववासानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृतइहमोऽन्यः पन्था विद्यते हिनाय प्रजापतिश्चर्दिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिगन्ध्योनिम् नरेर्येणां पदमिच्छन्ति वेदसः ओ देवेभ्यः दपति ओ देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरिषाय ब्राह्मये ऋतं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनीषाणाम् अमुं मनीषाणाम् सर्वं मनीषाणाम् तच्छय्यो रावृणीमहे रागं यज्ञाय रागं यज्ञपतये स्वस्तिरत्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् हिन्नो अस्तुद्धिपतेः पञ्चदुष्पदे ॐ शान्तिः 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 जातवेदसे सुनभाभसोमभराति यतो निदहादिवेदः सरपरिषदु दुर्गानि विश्वानामेव सिन्धुं दुर्गाद्विग्ने आभग्निवर्णां तमसा ज्वलन्तीं वैरोचनीं कर्मफलैर्दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसरसे नमः अग्ने त्वं वायुनाभ्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वाः ओस्त पृथिवी बहुलानुर्वी भवादोगायद्रयायलीयो विश्वानि नो दुर्गः जातवेदस्सुन्दन्ननामादुरितादिपर्ये अग्ने त्रिवन्मनसा गृणाणोः अस्माकं बोध्यविदाधनूनाम् कृतनादिधनं सहमानमुग्रमग्निकुम्भुमेव परमात्मस्तात् तनः परिसरदुर्गाणि विश्वाशामद्धेमो अदिदुरिताध्यग्ने प्रत्वासिगमीभ्योत्परेषु तनोदानभ्यस्तदस्ये वाञ्च आग्नेर्धनं विप्रयस्वास्मभ्यं दतोपगमाय तस्व आभिर्जष्टमहिजालिषित्वं तव एन्द्रविष्णार्णसिन्दनेम आकस्य विष्णुमणिसम्बसारो वैष्णवीं लोकयमादेन्ताम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् एषा देवी दुषमाणा न आघात् दुष्पाशी भद्रासुमनस्य माना त्वया दुष्टानुदमाना दुरुक्ताः बृहत्पदेमविदते सुवीराः त्वया दुष्टरिसर्पवदते वित्वया ब्रह्मागतश्रेयरुत्वया त्वया दुष्टश्चित्रं विन्धते वसुसानो दुसद्भद्रविणो नमेते एषा महीन्द्रो ददातु मेधान् देवी सरस्वती एनां मे अश्विना भावादत्तां पुष्करस्वता अप्सरासु ते मेधा गन्धर्वेषु सेन्मनः दैवीः मेधा सरस्वती रामां मेधा सुरभिर्विशता स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णां दधीजगम्याम् ऊर्ध्वस्वते मेधा बिन्वमाना सामां मेधा सुप्रतीकादिशुन्दाम् मयि मेधां मयि प्रजा मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजा मयि इन्द्रियं ददातु मयि मेधां मयि प्रजा मयि सूर्यो राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्
कर्मणा न प्रजयादनेन त्यागेनैके मृतत्वमानशो परेणनागं निहितं गुहायां विप्राजते तद्यतयो विशन्ति हे ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अहं विभावं परमेश्वरबोधं यत्पुण्डरीकं पुरमध्यदग्रस्तम् तत्राविदहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपादितभ्यम् ओ वेदाधौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः अस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यबहुतो दैवभे नमः नमस्ते अस्तु तन्वनय बाहुभ्यामुदते नमः यादृशुश्रविनमा शिवं बभूव ते धनुः हिमाचलभ्यायातमदयानो रुद्रप्रणय आदे रुद्रशिवातनूरघोरा पापकाशिनी अयानस्तनुभाषन्तमया यनिषन्तापिताकशी यामिषं यनिषन्तहस्ते विभर्षस्तवे हिमां यनिधृणामुदर्वाहिकं ते पुरुषं जगत् हिमेण वचसात्प्रागिरिसाध्यावदामसि अनानः सर्वमिज्जगदेक्ष्मघुं सुपरासत् अध्यवोचरति वक्ता प्रथमो देव्योऽभिषक् अयैवत्तधर्माहाञ्जं भजन् धर्माच्चयातु धान्यः असौव्यस्ताम्रो अरुणतमभृस्तु मङ्गलः ते सेवागं रुद्रा अभितो दीक्षसृता सहस्रतो वैशाखं हेडयीमहे असौव्यो धर्मनीलग्रीवो विलायिनः उदयनं गोपादृशन्नदृशन्नतहार्यः उदयनं विश्वाभूतानि दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे अथो ये श्रुत्वारोहं तेभ्यो कर्णमः प्रमुञ्चतन्मनस्वमुभयोराग्नियोर्जाम् आस्तदेहश्चैलभपराथा भगवो मम अवदत्य धनुस्वगुं सहस्रा शरदे सुदे विजयकल्याणामुगादिवोनस्वना भव विद्यन्नरुकपर्धिनो विशल्यो बाणवागं मुद अनेसन्नशेषवा पुरुषेशङ्गति यादेहे धर्मे दुष्टमहस्ते बभूवधेनुः यास्मान् विश्वदस्वमयक्ष्मया वरिभुजा नमस्ते अस्त्वायुधायान तदाय दष्टवेः उभाभ्यामुदधे नमो बाहुभ्यां तवदन्वने परिधेनन्वरोहेति रस्मान् विनक्तु विश्वतः अथो ये सुस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 ॐ नमः सोमाय रुद्राय नमः ताम्राय दारुणाय नमः शृङ्गाय नमः शपथये नमः उग्राय भीमाय नमः अग्रे वराय दूरे वराय नमः हन्त्रे गहनीयते नमो वृक्षेभ्यो नमस्काराय नमः शम्भवे नमयो भवे नमः शङ्कराय नमयस्कराय नमः शिवाय सुषुमदाय नमः तीर्थ्याय नमूल्याय नमः भार्याय भार्याय नमः प्रधरणाय भवत्रणाय नमः आधार्याय लाभ्याय नमः शस्याय नमः धर्मसिंहत्याय प्रभाख्याय त्र्यम्बकमविदामहे सुगन्धं वर्धिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकमविदामहे सुगन्धं वर्धिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकमविदामहे सुगन्धं वर्धिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् संतमे मयस्तमे प्रियंतमे नुभावस्तमे कामस्तमे गौमनस्तमे भद्रंतमे त्रयस्तमे मत्सस्तमे यशस्तमे भगस्तमे द्रविणन्तमे यन्तास्तमे धतास्तमे श्रवणस्तमे ददस्तमे विष्पन्तमे महस्तमे विष्टमे ज्ञात्रन्तमे सूष्टमे मृदोत्तमे श्रयनन्तमे लयस्तवर्धन्तमे मृदन्तमे यक्ष्मन्तमे रामयस्तमे जीवादुष्टमे दीर्घायुध्वन्तमे नमित्रन्तमे भयन्तमे सुगन्तमे शयनन्तमे सुषातमे सुदिनन्तमे सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमदेवते अयं विश्वस्यात्मेश्वरगं शाश्वतगं शममच्युतं नारायणं महाग्नेहं विश्वात्मानं नारायणम् नारायणपरो ज्योतिरात्मा नारायणपरः नारायण परं ब्रह्म नारायण परः
नारायणपरोऽध्याता ध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमौषधं कवितं समग्रयन्तं विश्वशम्भुवं पद्मघोषप्रदेहायं हृदयं चाप्तदामहम् अवानिष्टाविदस्कान्तेनाभ्यामुपरितिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् अन्तर्गं शाविस्तुलं भक्त्याघोषकन्निमम् अस्यान्ते सुचर्गं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् अस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः सोऽग्रभगवजन्तिष्ठन्नाहारमजनकविः ीरस्मयस्तदा अन्धामयलक्ष्मं देहमापादधनमस्करः अस्य मध्ये मण्डिशः ीलमध्यस्थाविद्वल्लेखे भवाश्वरः एवार्होतमत्रन्धे भेदावाहारोपम अस्याः शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्म शिभासः हेसेन्द्रश्रोक्तः परमेश्वरान् प्रथमं सत्यं परं ब्रह्मपुरुषं कृष्णमङ्गलम् ओर्धरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओमां पुष्पं वेद पुष्पवान् प्रजावान् वशमान् भवति चन्द्रभावां पुष्पं पुष्पवान् प्रजावान् वशमान् भवति एवं वेद ओमायतनं वेद आयतनवान् भवति अग्निर्वावायतनम् आयतनवान् भवति ओग्निरायतनं वेद आयतनवान् भवति आपोमाग्निरायतनम् आयतनवान् भवति एवं वेद ओपामायतनं वेद आयतनवान् भवति आयुर्वावायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद ओपामायतनं वेद आयतनवान् भवति असो वै तपन्नवामायतनम् आयतनवान् भवति यो मुष्यतमदायतनं वेद आयतनवान् भवति आपो वा मुष्यतमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रभावापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति ओ नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद ओप्सनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रदीयदायिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु हृदयराय वै श्रवणाय महाराजाय नमः यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं सम्यतां देवनारायणि नमोऽस्तुते विसर्गबन्धमात्राणि महाराक्षराणि च न्यूनानि चातिरिक्तानि समस्तदा ईश्वरः अपराधसहस्राणि क्रियन्ते सदृशं मया आसोर्यमिति मां मत्वा क्षमस्वता ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः हरि ओम दत्तत्रयीश्वरार्पणमस्तु श्री गुरुभ्यो नमः हरि ओम
दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी काली महाकाली कपालिनी काली काली महाकाली कपालिनी काली महाकाली कपालिनी काली काली महाकाली कपालिनी दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी भगवती भारती देवी सरस्वती भगवती भारती देवी सरस्वती अम्बे भवानी लक्ष्मी नारायणी अम्बे भवानी लक्ष्मी नारायणी हसिनी वासिनी साई जननी हसिनी वासिनी साई जननी हसिनी वासिनी साई जननी दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी काली काली महाकाली कपालिनी काली काली महाकाली कपालिनी दुर्गे देवी दुर्गति नाशिनी दुर्गे देवी दुर्गति नाशिनी भगवती भारती देवी सरस्वती भगवती भारती देवी सरस्वती अम्बे भवानी लक्ष्मी नारायणी अम्बे भवानी लक्ष्मी नारायणी हसिनी वासिनी साई जननी वासिनी वासिनी साई जननी वासिनी वासिनी साई जननी हसिनी वासिनी साई जननी दुर्गे दुर्गे देवी दुर्गति नाशिनी जय शिव शंकर बोल साधु जय शिव शंकर बोल जय शिव शंकर बोल साधु जय शिव शंकर बोल जय शिव शंकर बोल साधु जय शिव शंकर बोल जय शिव शंकर बोल साधु जय शिव शंकर बोल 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 साधु जय शिव शंकर बोल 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 साधु जय शिव शंकर बोल जय शिव शंकर बोल साधु जय शिव शंकर बोल जय शिव शंकर बोल साधु जय शिव शंकर बोल
तुम्हें नारायण कृष्ण राधा जय कृष्ण राधा
Krishna Krishna Hare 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 Rama Hare Rama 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 Hare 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 Krishna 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 Hare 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 Krishna Krishna Hare Baba आओ मेरे कीर्तन में
అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే శబరినాయక శాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే శబరినాయక శాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే శబరినాయక శాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే ముక్తిదాయక ప్రశాంతిదాయక అయ్యప్ప శరణమే స్వామి ముక్తిదాయక ప్రశాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే శబరినాయక శాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప శరణమే శబరినాయక శాంతిదాయక అయ్యప్ప శరణమే స్వామి అయ్యప్ప అయ్యప్ప శరణమే శాంతి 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 సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు శాంతి శాంతి शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।